याः सन्ति देवाः गन्धातरङ्गरमणीय जटाकलाप गौरीनिरन्तरविभूषितवामभाग नारायणप्रियमदङ्गमदापहार वाराणसीपुरपतिं भज विश्वनाथ गङ्गागङ्गे दीवप्रयातयोजनानां सदेरपि मुच्यते सर्वपापेभ्यः विष्णुलोकं स गच्छति प्राणासुगं पुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्तं गृहाणः परमेश्वरे मन्त्रपुष्पाञ्जलिं समर्पयामि मातेश्वरि गङ्गादेव्यै नमः ॐ देवतीर्थानि प्रचरन्ति श्रीकाष्ठानि गङ्गिनः तेषाग्निसहस्रयोजने वधन्वा नितन्मसि नमः सर्विदार्थाय जगदाधारहितवे शास्त्राङ्गोऽयं प्रणम्यस्तु प्रयत्नेन मया कृता अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन